विष्णुप्रियाय नमः भक्तजीवाय नमः जगन्मनाय नमः ऐश्वर्यदायकाय नमः गुहात्मजाय नमः सत्यदेवताय नमः विष्णुगत्ते नमः विष्णुगत्ते नमः विष्णुनेत्रे नमः विराजे नमः स्वराजे नमः श्रीपतये नमः वासुपतये नमः श्रीमते नमः शृंगारणे नमः श्रीवत्सलाय नमः शुभप्रियाय नमः विग्रहकारणे नमः शाश्वताय नमः श्रीवन्द्याय नमः मलोत्थाय नमः भक्तनदे नमः भावगम्याय नमः भवात्मजाय नमः महते नमः मंगलदायिने नमः महेशाय नमः महिताय नमः सत्यधर्मणाय नमः सदाधराय नमः सत्याय नमः सत्यपराक्रमाय नमः शुभांगाय नमः शुभगंधाय नमः शुभदाय नमः शुभविग्रहाय नमः पंचपातकनाशनाय नमः पार्वतीवन्दनाय नमः विश्वेश्वराय नमः विघ्नेश्वराय नमः वीरावराग्राय नमः कुमारगुरवन्दाय नमः सुन्दरासुरवन्दनाय नमः वल्लभाय नमः वराभयङ्कराय नमः सुधाकलशस्ताय नमः सुधाकलधाराय नमः पंचहस्ताय नमः प्रधानेश्वराय नमः पुराराधनय नमः श्री वरसिद्धिविनायक स्वामी देवताभ्यो नमो नमः नानाविध परिमल पत्र पुष्प अक्षत पूजां समर्पयामि धूपमाग्रापयामि ఈ బొబ్లు రేపు బొబ్లు కాలుస్తాడంట ఆడు పెడుతున్నాడు టీ ఓ బొబ్లు ఈరా నువ్వు పెళ్లి చేసుకుంటే తెలుస్తుంది ఎవరు బా నువ్వు కాలుస్తావు భయ్యా ఎప్పుడు బని కడ్డీ దూరంలో పెట్టుకో देवानां धूपोऽयं प्रदुष्यतां धूपमाग्रापयामि सात्वं द्रवस्य सम्यक्तं मन्यना योजितं वयं गुहाणमङ्गलं दीपं त्रैलोक्यं दिमिराभं भक्त्या दीपं प्रयिष्यामि देवाय परमात्मने राहिमां नरकाद्घोरादिव्यज्योतिर्मोऽस्तुते साक्षात् प्रत्यक्षदीपं दर्शयामि धूपदीपान्तरं शुद्धाचमनीयं समर्पयामि ఉట్టుకొట్టేదానికి మిస్ అయిపోయానా లైవా వెళ్ళిపోదా